ओम हेलो हरि ओम ओम द्योः शान्तिरन्तरिक्षगों शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शान्तिर्भवतु आनन्दकाले बहुराजलक्ष्मी शिवा प्रसादात् धनधान्यवृद्धिः बाधाहता शत्रुविनाशनेन ददाति दानं विपुलं धनायुः ददाति दानं विपुलं धनायुः सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हृतपापवृन्दं वाराणसीनाथ थमनाथनाथ श्रीविश्वनाथ शरणं प्रपद्ये श्रीविश्वनाथ शरणं प्रपद्ये सर्वमंगल्य मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते।